अस्य श्रीहरिहरपुत्रसहस्रनामास्तोत्रमालामन्त्रस्य अर्चनारीश्वरऋषिः अनुष्टुप्ः श्रीहरिहरपुत्रो देवता रां बीजं ह्रीं शक्तिः ऋं कीलकं श्रीहरिहरपुत्रप्रसादसिद्ध्यर्थे जपे विनियोगः न्यासा राम् अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः ह्रं करतलकरपृष्ठाभ्यां नमः एवं हृदयादिन्यासः ध्यानम् ध्यायेद् उमापतिरमापतिभाग्यपुत्रं वेत्रोज्ज्वलत्तरतलं भस्ताविरामं विश्वैकवश्यवपुषं मृगया विनोदं वाञ्चानरूपफलदं वरभूतनाथम् आश्यामकोमलविशालतनुं विजित्रवासो वासानमरुणोत्पलवामहस्तम् उत्तुङ्गरत्नमकुटं कुटिलाग्रकेशं चास्तारमिष्टवरदं शरणं प्रपद्ये स्तोत्रम् शिवपुत्रो महातेजः शिवकार्यधुरन्धरः शिवप्रदः शिवज्ञानी शैवधर्मसुरक्षकः शङ्खधारी सुराध्यक्षश्चन्द्रमौलिः सुरोत्तमः कामेशः कामतेजस्वि कामादिफलसंयुतः कल्याणः कोमलाङ्गश्च कल्याणफलदायकः करुणाब्धिः कर्मध्यक्ष शा कुर जगदीयो जगद्रक्षो जगदाननंदयक जयादिशक्तिसेव्यो जनह्लाद जिगीषुक जितेन्द्रिजित्रोधो जितदेवादिंगक जैमिन्यादशिसंस्यो जरामरणनाशक जनार्दनसु ज्येष्ठो ज्येष्ठादीगणसेविता जन्महीनो जिताोंनकेना पूजि परी पशुपति पंकजा सनपूजिहंता पुरत्राता परमैश्वर्यदायकः सेव्यः पञ्चब्रह्मपरायणः पार्वतीतनयो ब्रह्मपारानन्दपरात्परः ब्रह्मीष्टो ज्ञानन गुणगुण निपक गुणाध्यक्ष गुणा गुणा गुणानिधि गोपालेना पूजिता गोरक्षको गोधनदो गजारूढ़ो गज प्रिय गजग्रीव गजस्कंदो गभवस्तिर्गोपति प्रभु ग्राम गजाध्यक्ष दिग्गजना पूजिता गण्यक्ष जटाद जल निभो जैमिन्विूजिता जलंधर निहंत शोणाक्ष शोणवासक शोकहन शोभाक्ष सूर्यतेजस सुरार्चि सुर निर्वध्यशोणांग शालीपति सुज्योतिः शरवीरज्ञः शरश्चन्द्रनिबाननः सनकादिमुनिद्ययः सर्वज्ञानो प्रभुतुः विभुः हलायुधो हंसनिभो हाहामुखस्तुतः हा। हरिहरप्रियो हंसो हर्यक्षासनतत्परः पावनः पावकनिभो भक्तपापविनाशनः वसीतांगो भयत्र भानाशन ऋपुंड्रक स्त्री नयन स्त्री पुंडरांकितकपुरो देवरो देवारीकुनाशक तेजोस्तेजो देव राशिर्दशन दारुणो दोषहंता चा दूर्दंडो दंडनायक तनुष्प्राणीदाध्यक्षोधनो धर्म वत्सल धर्मो धर्मनरु शास्त्रपरायण शूलकर्णः शूलतनुः स्थूलाक्षः स्थूलबाहुकः तनुत्तमस्तमस्त अनुत्राणस्तारकेस्तजा सां पतिः योगीश्वरो योगनिधिर्योगीशो योगसंस्थितः मत्तो मलयाचलवासभू मन्दारकुसुमप्रत्यो मन्दमारुतसेवितः महाबासो महावक्ष मनोहरमदार्जितः मनोन्नतो महाकायो महानेत्रो महाहनुः मरुत्पूज्यो महान् मानदनो मोहनो मोक्षदायकः मित्रो मेद मेधमहौजस्ति महावर्षप्रदायकः भाषको भाष्यशास्त्रज्ञो भानुमान् भानुतेजसः विशग्भवानिपुत्रच्छ भवतारणकारणः नीलाम्बरो नीलनिभो नीलग्रीवो निरञ्जनः नेत्रत्रयो निषाधज्ञो नानारत्नोपशोभितः रत्नप्रभो रत् रमापुत्रो रमया परितोषितः राजसेव्यों राजद्दन रणदोर्दंडमंडि रमणो रेणुका सेव्यो रजनी चरणधारणः राट स्य ईशानयनाशन इवासो हे मनि हेम हयप्रियो हयग्रीवो हंसहरिहरात्मजः आटकस्पटप्रज्ञो हंसारूढेन सेवितः वनवासो वनाध्यक्षो वामदेवो वराननः वैवसत्पतिर्विष्णुविराड्रूपो विशाम्पतिः वेणुनादो वरग्रीवो वरभयानकरान्वितः वर्चस्वी विपुलग्रीवो विपुलाक्षो विनोदवान् वैणवारण्यवासश्च वामदेवेन सेवितः वेत्रहस्तो वेदनिधिर्वंशदेवो वरान् ह्रीङ्कारो ह्रीमना हृष्टो हिरण्यो हेमसम्भवः हुताशो हुत निष्पन्नो हुङ्काराकृतिसुप्रभः हव्यवाहो हव्यकरश्चाटाहासोपरातः अरुणरूपो रूपकरश्चचरो तनुरूपकः हन्थमन्त्रश्च हुतभु हेमाम्बरः सुलक्षणः निपप्रियो नीलवासः निधिपालो निरातपः प्रौढहस्तपस्त्राता तपो रक्षकस्वाव्यः मूर्धाभिषिक्तो मानी च मन्त्ररूपो मृडो मनुः मेधाभिमेधसो मृष्णुः मकरो मकरालयः मार्ताण्डमञ्जुकेशश्च मासपालो महौषधिः श्रोत्रियः शोभमानश्च सवित्ता सर्वदेशिकः चन्द्रः चन्द्रहासः शमः शक्तः शशिभासः शमादिकः सुदन्तः सुखपोलश्च षड्वर्णः सम्पदोदिपः गरळः कालकण्ठश्च गोमुखप्रभुः कौशिकः का कालदेवश्च क्रोशकः का क्रौशभेदकः का प्रियाकरः कृपालुश्च करवीरकरेरुकः कन्ददर्पदर्पहारि च कामदातकपालकः का कैलासवासो का वरदो विरोचनो विभावसुः बभ्रुवाहो बलाध्यक्षा पणामणिविभूषणः सुन्दरः सुमुखः स्वस्य सभाध्यक्षसभाकरः शरानिवृत्तशप्राप्तः शरणागतपालकः तीक्ष्णदन्त्रो जीजिग्मापिङ्गळाक्षः पिशाचः अभेद्यश्चाङ्गधाड्यश्च भोजनापालोतपभूपतिः कृद्रनाशो विशश्च दिग्देहो दैन्यदाहकः बडबापारिपुमुको व्यापको विशमोचकः हंसतः समरकृतः पुङ्गवः पङ्कजासनः विश्वदर्पो निशिताग्नो नागाभरणपूजितः भरतो भैरवाकारो भरणो वामनक्रियः सिंहास्य सिंहरूपस्य सेनापतिः सकारकः सनातनः सिद्धरूपि सिद्धधर्मपारायणः आदित्यरूपाध्यक्षज्ञश्च मृताब्दिनिवासभू युवराजो योगिर्वय उषस्तेजो उडप्रभः देवादिदेवो दैवज्ञस्ताम्रोष्टस्ताम्रलोचनः पिङ्गळाक्षः पिञ्चचूडाः पणामणिविभूषितः भुजङ्गभूषो भोगो भोगानन्दकरो व्याः पञ्चहस्तेन सम्पूज्य पञ्चबाणेन सेवितः भवो भानुमयः प्राज्यापत्यस्वरूपकः स्वश्चन्दश्चन्द्रशास्त्रज्ञो दान्तो देवमनप्रभुः दशभुक्षदशाध्यक्षो दानवानां विनाशनः सहस्राक्षः शरोत्पन्नः शतानन्दसमागमः रुद्राद्रिवासो गम्भीरो गन्धग्राहो गणेश्वरः ओमेदोमेजो गण्डकावासो परिवारितः परिवेशः पदज्ञानिः प्रियङ्गुद्रुमवासकः गुहावासो गुरुवरो वन्दनीयो वदन्यकः वृत्ताकारो वेणुपाणिर्वीणदण्डधरोहरः ऐमिड्यो ह्रोद्रुपसुभगो हौत्रज्ञश्चौजसः पतिः पवमानः प्रजातन्त्रप्रदो दण्डविनाशनः निमिड्यो निमिषार्धज्ञो निमिषाकारकारणः िगुढावो लिडाकारो लक्ष्मीवन्द्यो वरप्रभुः लिडाज्ञः पिङ्गळावासः सुषुम्नामद्यसम्भवः भिक्षाटनो भीमवर्ति वरकीर्तिसबेश्वरः वाचातीतो वरनिधिः परिवेत्त प्रमाणकः अप्रमेयो निरुद्धश्चप्यनन्तादित्या सुभप्रभः वेषप्रियो विषग्राहो वरदानकरोत्तमः विपिनो वेदसारश्च वेदान्तै परिशोषितः वक्रागमो वर्चवर्चा वर्च वर्च बलदाता विमानवान् वज्रकान्तो वंशकरो वटुरक्षाविशारदः वपक्रीडो विप्रपूज्यो वेलाराश्च कोलाहलः क्रोडनेत्रः क्रोडस्यश्च कपालवृत् कुञ्जरेढ्यो मञ्जुवासः क्रियामणः क्रियाप्रदः क्रीडनाथाः कीलहस्ताः क्रोशमानो बलादिकः कनको होद्रुभागि कवासः कचरः कगः गणको गणनिर्दुष्टो गुणत्यागिः कुशाधिपः पाटलः पत्रधारी च पलाशः पुत्रवर्धनः पित्रसच्चरितः प्रेष्टः पापभस्मा पुनः शुचिः आलनेत्रा पुल्लकेश पुल्लकल्लारभूषितः मणिसेव्या पट्टभत्र पटुर्वाग्निवयोदिकः चोरनाट्यश्चोरवेषुश्चोरज्ञश्चौर्यवर्दनः चञ्चलाक्षाश्च मरको मरीचिर्दमगामिकः मृढाभो मेषवाहश्च मैथिल्यो मोषकामनुः मनुरूपो मनु मन्त्रदेवो मन्त्रराशिर्महादृढः स्तूपिग्नो धनदाता च देववृन्दश्च कारणः य प्रियमुवक्रीडा विवेक्षण दधिप्रियो दुरादर्शो दारुपालो दुनूज दामोदरो दामदरो दक्षिणाूर्तिपक शचीपूज शणश्चंद्रचूडो मनु प्रिय गूडरूप गुड़ाकेश गुड़ा कुलधरायण तालकंठो गाडगत्रो गोत्र रूपः कुलेश्वरः तालकंठो गाडगत्रो गोत्र रूपो कुलेश्वरः आनंद भैरव आराध्यो हयमेधा फलप्रदः अद्यन्नासक्तहृदयो गूढान्नप्रीतमानसः कृतान्नासक्तो हृदयो गौराङ्गो गर्वभञ्जकः गणेशपूज्यो गगनगणानां प्रतिरोचितः छद्महीनः शशिरथः शत्रूराण् प्रतिरङ्गिनः चराचरामयः शान्तः शरबेशः शतातपः वीराध्यक्षो वक्रगमो वेदाङ्गो वेदपारगः पर्वतारोहणपूषः प्रजापतिः भावज्ञो भवरोगज्ञो भवसागरतारणः चिदग्निदेहश्चिद्रूपश्चिदानन्दश्चिदाकृतिः नाट्यप्रियो नरपतिर्नरनारायणार्पितः निषादराजो निहारो नेष्ठानिष्ठुरभाषणः निम्नप्रियो नीलनेत्रो नीलाङ्गो नीलकेशकः सिंहाक्षः सर्वविघ्नेशसामवेदपरायणः निम्नप्रियो नीलाङ्गो नीलकेशकः सिंहाक्षो सर्वविघ्नेशसामवेदपरायणः कनकादिमुनिध्येयः सर्वरीशषडाननः सुरूपः सुलभः स्वर्गः शचिनाथेन पूजितः काकिनः कामदहनो दग्धपापो धराधिपः धामग्रन्थिशतस्त्रिशंस्तत्रिपालश्च तारकः ताम्राक्षस्त्रीक्षदंस्पृष्टतिलपोच्चलस्तिधोलरः माण्डोकर्णमृढाधीशो मेणोवर्णो महोदरः मार्ताण्डभैरवाराद्यो मणिरूपमरुद्वहः माषप्रियो मधुपानो मृणालो मोहिनीपतिः महाकामेशतनयो माधवो मदगर्भितः मूलधराम्बुजवासो मूलविद्यास्वरूपकः स्वस्थः स्वस्तिवाक्यः सुह्रतायुधः मणिपूराब्जनिलयो महाभैरवपूजितः अनाहतारब्जरसिको ह्रीङ्कारसपेशलः भ्रूम्यवासो भ्रूका तो भारद्वाज प्रपूजि सहस्ररांबुजवासवितावाचक ता मुकुंद गुणातीत गुणपूज्यो गुणाश्रय धन्य धनबृदाहोधनाधानकुज महाशयो महीति तो महाहीनो मदाचि माठरो मोक्षफलदः सत्वैरिकुलनाशनः पिङ्गळः पिञ्चषोडश्च पिशिताश पवित्रकः पायसान्नप्रियः पर्वपक्षमासविभाजकः वज्रभूषो वज्रकायो विरिञ्चो वरवक्षणः विज्ञानकलिकामृदो विश्वरूपप्रदर्शकः ढम्भज्ञो धमघोषज्ञो दासपालस्तपौजसः द्रोणकुम्भाभिषिक्तः रोहिनाशक्तपातुरः महावीरेन्द्रवरदो महासंसारनाशनः लाकिनी हाकिनी लब्धो लवणाम्बलोधिधारणः काकिला कालपाशाग्नकर्पबन्धो विमोषकः मोचको मोहनिर्भिन्नो भगराद्यो बृहत्तनुः अक्षयो क्रूरवरदो वक्रागमविनाशनः लाकिनः सूर्यतेजस्वि सर्वभूतश्च सद्गुरुः स्वतन्त्रः सर्वतन्त्रेशो दक्षिणाधिगतीश्वरः सच्चिदानन्दकनिकः प्रेमरूपः प्रियङ्करः मिथ्याजगदिष्ठानो मुक्तिदो मुक्तिरूपकः ममुक्षुः कर्मफलदो मार्गदोशोतकर्मटः महाबुद्धो महाशुद्धः शुकवर्णः शुकप्रियः सोमप्रियः स्वरप्रीतः पर्वराधानतत्परः अजपो जनसंसश्च हलवापाणि प्रपूजितः अर्चितो वर्तनो वाग्निवीरवेषो विदुप्रियः लास्यप्रियो लयकरो लाभालाभविवर्जितः पञ्चाननः पञ्चगूढः पञ्चयज्ञफलप्रदः पाशहस्तपावकेशः पर्जन्यसमगर्जनः पापारिपरमोदारः प्रजेशः पङ्कशासनः नष्टकर्मा नष्टवैरा इष्टवृत्तिप्रदायकः नागाधीशो नष्टपाप इष्टनामविधायकः सामरस्यश्चाप्रमेयः पाषण्डीपर्वतप्रियः पञ्चकृत्यपरः पाता पञ्च पञ्चपञ्चा इतिशायिकः पद्माक्षः पद्मवदनः पावकवाविप्रियङ्करः कार्तास्वाराङ्गो गौराङ्गो गौरीपुत्रधनेश्वरः गणे श्लाश्लिष्टदेहश्च शितांशुशुभदीपतिः दक्षस्पंशो दक्षकरो वरः कात्यायिनीसुतः सुमुखो मार्गणो गर्भो गर्वभङ्गकुशासनः कुलपालपतिः श्रेष्ठो पवमानः प्रजाधिपः दर्शप्रियो निर्विकारा दीर्घकायो दिवाकरः भेरिनादप्रियो बृन्दो बृहत्सेन सुपालकः सुब्रह्म ब्रह्मरसिको रसज्ञो त्रिमिरत्नो मिहिराम्बा महानीलसमप्रभः श्रीचन्दनाविलिप्ताङ्गश्रीपुत्र श्रीतरुप्रियः लाक्षवर्णो लसत्कर्णो रजनीध्वंसीस्निभः बिन्दुप्रियो अम्बिकापुत्रो भैन्दवो बलनायकः आपन्नतारकस्तप्तस्तप्तकृच्छफलप्रदः मरुद्वरुद्रो महाशकवर्णश्चिरावासुषिकप्रियः आयुष्माननघोधूत आयुर्वेदपरायणः हंसः परमहंस्तश्चाप्यवधूताश्रमप्रियः आशुवेगोष्वहृदयो हयधैर्यफलप्रदः दुमुको दुर्मुको विघ्नो निर्विघ्नो विघ्ननाशनः आर्यो नाथुर्यमाभासः पल्गुणपाललोचनः अरातिग्नो गणग्रीवो ग्रीष्मसूर्यसमप्रभः गिरीटीकल्पशास्त्रज्ञकल्पानलविधायकः ज्ञानविज्ञानफलदो विनाशनः वीरमार्ताण्डवरदो वीरबाहुश्च पूर्वजः वीरसिंहासनो विक्तो वीरकार्योस्तधानवः वा नरवीरसुहृद्भ्रातृनागरत्नविभूषितः वाचस्पतिः पुरारीतसंवर्तः समरेश्वरः भुरुवाग्मी ह्युमापुत्र उडुलोकसुरक्षकः शृङ्गाररसम्पूर्णः सिन्दूरतिलकाङ्कितः कुङ्कुमाङ्कितसर्वाङ्गः कालकेयविनाशनः मत्तनागप्रियो नेथा नागगन्धर्वपूजितः सुस्वप्नबोधको भोद बोधो गौरीसुस्वप्ननाशनः चिन्ताराशिपरिध्वंसि चिन्तामणिविभूषितः चराचरजगस्रष्टा चलतुट्टण्डकर्णयो मुकुराशो मूलनिधिर्निव्यवेशितः नीलनेत्रो नयप्रदः केदारेशः किरातश्च कालात्मकल्पविग्रहः कल्पान्तभैरवाराध्यकाकपत्रशरायुधः कालकाष्ठास्वरूपश्च ऋतुर्वर्षादिमावासवान् दिनेशमण्डलावासो वासवादिप्रपूजितः बहुलस्तम्भकर्मज्ञपञ्चाशद्वर्णरूपकः चिन्ता हीनश्चिदाप्रान्तचारुपालो हलायुधः बन्दूककुसुमप्रज्ञपरगर्वविभञ्जनः विद्वत्तमो वीराध्यग्नसच्चित्रचित्रकर्मकः सङ्गीतलोलुपानाः स्निग्धगम्भीरपूजितः पुङ्गवक्त्रास्तवरस्ताभ्राभो भ्रमरेक्षणः लीलाकमलहस्ताब्जो बालकुन्दो विपूजितः लोद्रप्रसवशुभाभहाशीरीषकुसुमप्रियः रासत्राणकरस्तत्त्वं तत्त्वं वाक्यार्थबोधकः वर्षीयांश्च विधिस्तुष्यो वेदान्तप्रतिपादकः मूलभूतो मूलतत्त्वं मूलकारणविघ्नः आधिनाथो क्षयफलपाणिर्जन्म पराजितः गानप्रियो गानलोलो महेशो विज्ञानमानसः गिरिजास्तन्यरसिको गिरिराजवरस्तुतः पीयूषकुम्भहस्ताब्ज पाशत्यागी चिरन्तनः सुधालासवक्त्राब्ज सुहृद्रुक्मफल्वेपित्सः हा। रत्नहाट कबूषाङ्गो रावणादिप्रपूजितः नन्क कालेश सुतपितः क्रौंच गर्व विनाशनः आशेष जन सम्मोह आर्य विद्या फलप्रदः अवभद् भू कूलुंगो केतकी करन्दरः केतकी कुसुमप्रीतः कलभय परिवारितः एकाप्रियः कार्तिकेयः सारंगनिन्दप्रियः तातकाला असंतुष्टं मरि मृगसेवितः अम्रकूटाद्रिसञ्चारि चाम्नाय फलदायकः धृताक्षसूत्रपाणिश्चप्यक्षिरोगविनाशनः मुकुन्दपूज्यो मोहाङ्गो मुनिमानसतोषितः तैलाभिषिक्तसुशीरास्तज्जनीमुद्रिकायुतः हठाता कामनः प्रीतस्तमोगुणविनाशनः अनामायोऽप्यनादर्शष्टार्जुनो नापहृतप्रियः षाड्गुण्यपरिसम्पूर्णः सप्तादिहश्वागहैः वेतशोको प्रसादज्ञः सप्तप्राणवरप्रदः सप्ताश्चिप्ता त्रिनयस्त्रिवेणिफलधायकः कृष्णवर्त्मा वेदमुको दारुमण्डलमत्यगः वीरनूपुरपदाब्जो वीरकङ्कणपाणिमान् विश्वमूर्तिः शुद्धः शुद्धभस्मानुलेपनः शुभं शुम्भदस्विनी तिनी सम्पूज्यो रक्तबीजकुलान्तकः विषादादिस्वरप्रीतः नमस्कारफलव्रदः भक्तारी पञ्चधातयी सज्जीकृतशरायुधः अभयङ्करमन्त्रज्ञः कुब्जी काम मंत्रह विग्रहह धूम्राष्ट स्प्रोग्र तेजस्वि दशकंठ विनाशनह आशुगयुध स्तोपजो पाषायुधसुपाणिश्च कपालयुधसद्भुजः सहस्रश्रीर्वदनः सहस्रद्वयलोचनः नानाहेतिर्धनुष्पाणिः नानास्रग्भूषणप्रियः आश्यामकमोलनतनुर्प्राक्त उक्ताङ्गलोचनः द्वादशाहकृप्रीतः पौण्डरीकफलप्रदः आप्तोर्या वक्रतुयमश्च पशुबन्धस्य पलदो वाजपेयात्मदैवतः आब्रह्मकीटजनानवात्मा चकप्रियः पशुपाशविभाज्ञपरिज्ञानप्रधायकः कल्पेश्वर कल्पयोर्यो जातवेदप्रभाकरः कुम्बीश्वर कुम्भपाणिः सिंहवक्त्रप्रमर्दनः कोपिलक्पकणानाकर्णिः कालनाशनतत्पनः नैयायिकमत्तश्च बौद्धसङ्गविनाशनः धृतहेमाब्जापाणिश्च होमसन्तुष्टमानसः पितृयज्ञस्य फलदः पितृवजनरक्षकः पदातिकर्मनिरतः पृषदाज्यप्रदायकः महासुरवरोद्युक्तः स्वास्त्रप्रत्यस्त्रवर्षकः महावर्षतिरोदानः तिरोदानः नागधृतकाराम्बुजः नमः स्वास्य वषट् वौषट् महीरसदृक्सुग्रीवो महिरसदृशस्तवः तन्त्रिवादन हस्ताग्रसङ्गीतप्रीतमानसः चिदंशमुपुरावासो मणिकोटाद्रिसञ्चरः लीलासञ्चारतनुकोलिङ्गशास्त्रप्रवर्तकः राकेन्दुद्युतिसम्पन्नो यागकर्मफलप्रदः मैनाकगिरिसञ्चारिमधुवंशविनाशनः का कालखण्ड उपुरासः तामालनिज तैजसः